શરૂઆત કરીએ. સિદ્ધ ચક્રના ગુણગણા ચૈતના વિપાર વાંછિત પૂરે દુઃખ હરે વંદો વારંવાર. સિદ્ધ ચક્ર આરાધતા ઉગે વાંછિત કોટ. સિદ્ધ ચક્ર મુજ મન વસ્યો વિનય કહે કર જોડ. યસ્યા પ્રભાવાત વિજયો જગત્યા સપ્તાંગ રાજ્યં ભુવિ ભૂરિ ભાગ્યં. પરાત્ર દેવેન્દ્ર નરેન્દ્ર કાસ્યા તત્સિદ્ધ ચક્રં વિદધાતુ સિદ્ધિં. અરહંતો ભગવંત ઇન્દ્ર મહિતા સિદ્ધાશ્ચ સિદ્ધિ સ્થિતા. આચાર્ય જિન શાસનો નતિ કરા પૂજ્યા ઉપાધ્યાયકા. શ્રી સિદ્ધાંત સુપાઠકા મુનિવરા રત્નત્રયારાધકા. પંચૈતે પરમેષ્ઠિના પ્રતિદિના પુરવંતુ મંગલમ. સકલ મંગલ પરમ કમલા ભવકોટિ સંચિત પાપનાશન. નમો નમઃ. હરિહંત સિદ્ધ સુરેશ વાચક સાધુ દર્શન સુખકર. વર જ્ઞાન પદ ચારિત્ર તપરે નમો. શ્રી સિદ્ધ ચક્ર પસાય સંકટ આપદાનાશે સવે. વળી વિસ્તરે સુખ મનોવાંછિત. નમો. સોભ્યં નમઃ શ્રી ભુવનાધિરાય. તુભ્યં નમઃ શિખિકલામલભૂષણાય. તુભ્યં નમઃ શ્રી જગત પરમેશ્વરાય. તુભ્યં નમો જિનભવોદધિશોષણાય. ચત્તારી મંગલં પર્યન્તા મંગલં. શીઘ્રા મંગલં સાહુ મંગલં. કેવલી પન્નતો નમો મંગલં. ચત્તારી લોકોત્તમા પર્યન્તા લોકોત્તમા. શીઘ્રા લોકોત્તમા સાહુ લોકોત્તમા. કેવલી પન્નતો નમો લોકોત્તમા. ચત્તારી શરણં પ્રવચ્ચામિ. હરિહંતે શરણં પ્રવચ્ચામિ. સિદ્ધે શરણં પ્રવચ્ચામિ. સાહુ શરણં પ્રવચ્ચામિ. કેવલી પન્નतं નમઃ શરણં પ્રવચ્ચામિ. ઓમ હ્રીં નમો અરિહંતાણં. ઓમ હ્રીં નમો આયર્યાણાં. ઓમ હ્રીં નમો લોય સવસાહુણાં. ઓમ હ્રીં નમો અરિહંતાણાં. ઓમ હ્રીં નમો આયર્યાણાં. ઓમ હ્રીં નમો લોય સવસાહુણાં. ઓમ હ્રીં નમો અરિહંતાણાં. ઓમ હ્રીં નમો આયર્યાણાં. ઓમ હ્રીં નમો લોય સવસાહુણાં. ઓમ પરમેષ્ઠિ નમસ્કારં. સારં નવ પદાત્મકં.
आत्मरक्षाकरं वज्र पञ्चरागं स्मराम्यहम् ॐ नमो अरिहन्ताणं शिरस्तं शिरसि स्थितम् ॐ नमो सिद्धाणं मुखे मुखपटं वरम् ॐ नमो आयर्याणम् अङ्गरक्षातिशायिनि ॐ नमो उवजायाणम् आयुधं हसयोधरणम् ॐ नमो लोये सवसाहुणम् मोचके पादयो शुभे एषो पञ्चनमोकारो शीलावज्रमयि तले सर्वपावपणाशनो वक्रो वज्रमयो बहिः मङ्गलाणं च सौरेशें आदिराङ्गरघातिकम् स्वाहन्तं च परं ज्ञेयं परमं भूरि मङ्गलम् वक्रोपरिवज्रमयं पीडानं देहरक्षणे महाप्रभावरक्षेयं शूद्रोपद्रवनाशिनि परमेशि पदोद्भूता कथिता पूर्वसूरिभिः यश्चैवं कुरुते रक्षां परमेशि पदैः सदा तस्य न स्यात्मयं व्याधि राधिष्यापि कदाचन आत्मावासक शब्द लेजो અને ચારે બાજુ ભૂમિ ઉપર સ્વાહા બોલાય એટલે પૂજન કરજો ઓમ ભૂરસી ભૂતદાત્રે સર્વભૂત હિતે ભૂમિ શુદ્ધિમ કરો કરો ઓમ આપ ધારણ કરજો મંત્ર સ્નાન ઓમ નમો વિમલ નિર્મલાય સર્વ તીર્થ જલાય પામ પામ વામ વામ જ્વેમ શ્વેમ અસુચિ સુચિર ભવામિ બંને ભુજાઓ પર હાથ રાખજો ओम विद्युत स्फुलिंग महाविद्ये सर्वकल्मषं दह दह डाबो हाथ हृदय ऊपर ओम विमलाय विमल चित्ताय ज्वें श्वें शिवा ओम स्वाहा हा स्वाहा ओम काक्षे शिवा ओम स्वाहा ओम पक्षे शिवा ओम स्वाहा ओम पक्षे आत्मवासक लेजो અને ક્ષેત્રપાલની ડેરી છે ત્યાં પૂજન કરજો ओम अत्रस्थ क्षेत्रपालाय ओम ह्रीं
ध्यत प्रभावपटलं शिवप्रदाम् अर्हतादिसमलङ्कृतं पदे सिद्धजगमिदमस्तु न श्रिये। चलो अधिष्ठायक देवी देवताओं सौથી પહેલા આહ્વાન મુદ્રા श्री अर्हतादिसमलङ्कृत सिद्धचक्र देशायका विमलवाहन मुख्य देवा देव्यश्च निर्मलदशो दिगिनाग्रहाश्च सर्वे समावतरता धृतमुत्सवेत्र ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अस्य उषा सिद्ध परमेष्ठिनः अत्र अवतरत संवाउषट् नवसिद्ध परमेष्ठिभ्यः श्री अर्हतादिसमलङ्कृत सिद्धचक्र देशायका विमलवाहन मुख्य देवा देव्यश्च निर्मलदशो दिगिनाग्रहाश्च सर्वे तिष्ठत सुखेन निजासनेषु ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अस्य उषा सिद्ध परमेष्ठिनः अत्र तिष्ठता ठः ठः नमः सिद्ध परमेष्ठिभ्यः श्री अर्हतादिसमलङ्कृत निष्ठायका विमलवाहन मुख्य देवा देव्यश्च निर्मलदृशो दिगिनाग्रहाश्च सर्वेऽपि मे भवत सन्निहिता प्रमोदात् ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अस्य उषा सिद्ध परमेष्ठिनः मम सन्निहिता भवत वा षट् नमः सिद्ध परमेष्ठिभ्यः श्री अर्हतादिसमलङ्कृत सिद्धचक्र देशायका विमलवाहन मुख्य देवा देव्यश्च निर्मलदृशो दिगिनाग्रहाश्च साकम्यमेव यजनावधिरत्र सर्वै ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अस्य उषा सिद्ध परमेष्ठिनः पूजां यावत् अत्रैव स्थातव्यं नमः सिद्ध परमेष्ठिभ्यः श्री अर्हतादिसमलङ्कृत सिद्धचक्र देशायका विमलवाहन मुख्य देवा देव्यश्च निर्मलदशो दिगिनाग्रहाश्च सर्वे भवन्तु वरदे अभृतामद्रश्य ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अस्य उषा सिद्ध परमेष्ठिनः परेशमदस्य भवता फट् नमः सिद्ध परमेष्ठिभ्यः श्री अर्हतादिसमलङ्कृत सिद्धचक्र देशायका विमलवाहन मुख्य देवा देव्यश्च निर्मलदशो दिगिनाग्रहाश्च पूजां प्रतीक्षतमया विहितां यथावत् ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अस्य उषा सिद्ध परमेष्ठिनः इमां पूजां प्रतीक्षत नमः सिद्ध परमेष्ठिभ्यः नवपत्नी आराधना अरिहंत पद ध्यातो थको अरिहंत रूपी वीर जिनेश्वर उपनिषे सांभळ तो चितलाई रे आत्म ज्ञाने आत्मा उपनसन्नानमहोमयाणं सपाडी हेरासन संधियाणं सदेशणानंदीय सज्जनाणं नमो नमो सयाजिनाणं ॐ ह्रीं सप्रातिहार्यातिशयशालिभ्यः श्री अर्हद्भ्यो नमः ॐ ह्रीं नमो अरिहन्ताणम्
કરી અતુલ આતમ બળ વડે આંતર વિભુની કંદના સિદ્ધાણમાનંદરમાલયાણમ નમો નમોનંત ચૌકયાણમ સંવર્ધકમખયકારયાણમ જન્મં જરા દુઃખ નિવારયાણમ ઓમ હ્રીમ પ્રાપ્તાનંદ ચતુષ્ટયભ્યઃ શ્રી સિદ્ધેભ્યો નમઃ ઓમ હ્રીમ નમો સિદ્ધાણમ लोकाग्रभागे सिद्धशीला उपरे विराजताम् कयपुग्रहाणं नमो नमो सूरसमपहाणं सदर्शनाणं समायराणं अखंड शक्ति सगुणाय राणं ओम ह्रीं पंचाचार पवित्रेभ्यः श्री सूर्यभ्यो नमः ओम ह्रीं नमो आयर्याणम् परमेष्ठिना त्रिजापदे जे स्थान पावन कामता
तथविधारण तत्पराणां नमो नमो वायगकुञ्जराणां गणस्य साधारण सारयाणां संवक्षणावज्यमन्तराणाम् ॐ ह्रीं शुद्ध सिद्धान्त ध्यापन प्रवणेभ्यः श्री उपाध्यायेभ्यो नमः। ॐ ह्रीं नमो वज्रायाणाम्। शासन दणा उद्यानने विलोलुनित जेराखदा चौके पदे तिलरंकरा दिन वर्णवान विसुराजना ओते बड़े पढ़े पढ़ावे पढ़ार उन्नयना उपाध्याय शुभ चरण संसाह्य संजमाणं नमो नमः शुद्ध दयादमाणं तिगुत्तिगुत्काण समाहियाणं मुनिन्दमानन्द पयाक्षियाणं ॐ ह्रीं सिद्धि मार्ग साधन सावधानेभ्यः श्री सर्व साधुभ्यो नमः। ॐ ह्रीं नमो लोये सर्व साहुणाम्। सजिमात तात स्वजन संबंधी प्यारा सौ परिवार ने माया में ममता न धारी स्वार्थ भरा संसार में बड़े साधना एकांत मारे पूर्ण पदनी जन्मना श्री श्रवणना सुख कल्लीन जे निशकिन रहे उपसर्गने परिसहकणि वणचार जे हस्तासहे दशविध साधु धर्मनि करे भावती आराधना इष्ट मनना शुभ चरणमा परवार धार समामहाव्रत आड़ता जे आकरा सभी जीवना वरहे मणि परे ओपता से तू सकल कल्याणना समरणा शुभ चरणमा करुणावती
योगने प्रशंसा न कदी निंदक प्रतिफल द्वेष न कलुभावती हो वंदना जीर्णोतते रुइलक्षणस्स नमो नमो निर्मलदंशनस्स मिषत्रनाशै समुग्रवस्स मूलस्स शुद्धं महातुमस्स ॐ ह्रीं तत्त्वरुचिरूपाय श्री सम्यक् दर्शनाय नमः ॐ ह्रीं नमो दंशनस्स मारा प्रभुवे जे प्ररोप्यो हे ज साचु एक छे सत्य छे निसंग छे ते प्राण छे आधार छे सर्वा प्रकृति अंतरे हो स्थापना दर्शन बना शुभ चरण नमो नमो नारायण दिवाय रस पंचपया सुयदारगस सत्तान सवत पयास गस ओम ह्रीं तत्त्वावबोध रूपाय श्री सम्यक् ज्ञानाय नमः ओम ह्रीं नमो नारायण कर्म खपावी दिया केवल लही प्रभु शुभ समय
धन्यधन्यसख्यस्य नमो नमो संयमवीर्यस्य सभावनसङ्गविवर्ध्यस्य निवारणदायी समुज्जयस्य ॐ ह्रीं तत्त्वपरिणतिरूपाय श्री सम्यक् चारित्राय नमः ॐ ह्रीं नमो चारित्रस्य चारित्रमोह विनाशति अविजन सुसंयम आमता इंद्रियनो विक्रियति आत्म विशुद्धि कारता हे पंच समिति भोक्ति त्रय समापनी सेवन चारित्रमा शुभ चरण इच्छारोधे संवरि परिणति समता योगेने नमो नमो देवतमो भरस्य अनेकलब्धेन निबन्धनस्य दुसज्जाय खाणस्य वसाहनस्य ॐ ह्रीं केवल निर्जरा रूपाय श्री सम्यक् तपसे नमः ॐ ह्रीं नमो तपस्य सोळे निकाचित गातिकर धर्मोत्तणा समुदायने उपासना भूमिकार सगळा पूर्णकरे संस्कार आणि योगादी व्याधियो जेनो करे संघातना एकपतना शुभ चरण शुभ चरण करुभावती हो वंदना बीजो वाले ओम ह्रीं अष्टवर्गाय ओम ह्रीं अनाहत देवाय ओम ह्रीं सर्वलब्धि पदेभ्यो नमः अनंत लब्धि निधानाय श्री गौतम स्वामी ने नमः गण संपत समृद्धाय श्री सुधर्म स्वामी ने नमः ओम ह्रीं अनंत अनंत गुरु पादुकाभ्यां ओम ह्रीं अर्हं श्री सिद्ध चक्राधिष्ठायकाय श्री विमल वाहनाय ओम ह्रीं श्री चक्रेश्वर्यै ओम ह्रीं श्री अप्रसिद्ध सिद्ध चक्राधिष्ठायकाय ओम ह्रीं अर्हं जिन प्रवचनाधिष्ठायकाय श्री गणिपीठक यक्षराज आदि अधिष्ठायकेभ्यः ओम ह्रीं श्री जयादि देवीभ्यः ओम ह्रीं षोडश विद्या देवीभ्यः ओम ह्रीं चतुर्विंशति यक्षेभ्यः
ॐ ह्रीं चतुर्विंशति यक्षिणीभ्यः ॐ ह्रीं चतुरद्वारपालेभ्यः ॐ ह्रीं चतुर्वीरेभ्यः ॐ ह्रीं दशदिक्पालेभ्यः ॐ ह्रीं नवग्रहेभ्यः ॐ ह्रीं नवनिधिभ्यः વાસ્તક્ષાને લેજો અને ડાબી બાજુ વાસ્તક્ષેપ કરજો. ભૂતા ભૂમિ ચરા વ્યોમા ચરાસ્તિર્યક્ષરા અપે બલિ પૂજા પ્રતિષ્ઠન્તો સંતો સંગસ્ય શાંતये જીનાસ્તથા સાવધયશ્ચતુર્ધા સત્કેવલज्ञानघना स्त्रिधा च द्विधा मनःपर्ययशुद्धबोधा महाशया सुकोष्ठसद्वीजपदानुसारे धियो द्विधा पूर्वधराधिपाश्च एकादशाङ्गाष्टनिमित्तविज्ञा महाशया संस्पर्शनं सन् श्रवणं समन्ता दास्वाकरग्राणविलोकनानि सम्मेन संश्रोततया विदन्ते महर्षयः आमर्ष विप्रोणमलकेलजल्ला सर्वौषधिदृष्टिवचो विशास्य आशीर्षघोरपराक्रमश्च महर्षयः प्रश्न प्रधान श्रवणा मनोवत् वपुर्बला वै क्रियलाभिमन्त श्रीचारणो व्योम विहारिणश्च महर्षयः घृतामृतक्षीरमधो निधर्मो परेशवाणी धिरभिस्रवन्त अक्षीर्ण संवास महानसाश्च सुशीत तेजो मयताप्तलेश दीप्तं ततोग्रं च तपश्चरन्त विद्या प्रसिद्धा अणिमानिसिद्धा अन्येऽपि ये केचन लाभ्यमन्ता ते सिद्धचक्रे गुरुमण्डलस्था ॐ ह्रीं तथाहं नम इत्युपेता महर्षयः सन्तु सतां शिवाय महर्षयः सन्तु सतां शिवाय ॐ अज्ञहीनं क्रियाहीनं मन्त्रहीनं च यत्कृतं तत्सर्वं कृपया देव क्षमन्तु परमेश्वर आह्वानं नैव जानामि न जानामि विसर्जनं पूजाविधिं न जानामि प्रसिद्ध परमेश्वर આનો આસક્ષર બીજા સ્વાહા બોલાય એટલે આખા યંત્ર પર ઊંધી રીતે આસક્ષર કરજો. શ્રી સિદ્ધચક્રાધીષ્ઠાયકા દેવાદેવ્યશ્ચ સ્વસ્થાनं ગચ્છન્તો ગચ્છન્તો પુનરાગમનાય પ્રસિદ્ધન્તો પ્રસિદ્ધન્તો स्वामी समाश्मणो वंद्यो जानी जाय निश्चयाय मधेण वंदामे शिक्षाकर्ण सुनिस भगवान जिन शासन वंदन करने का अवसर काम
सर्वमंगल मांगल्यं सर्वकल्याणकारणं प्रधानं सर्वधर्माणां शरणं जयते।